प्रेणापूजन प्रयोगः ओं वाद्योः वाद्यं हस्त्योः वर्घ्यं मुखे आचमनीयं जलं समर्पयामि। हरि ओं मां पञ्चाङ्गपीठस्थदेवी देवताभ्यो नमः। अथ सर्वाङ्गे स्नानं मायों। हरि ओं मायों शुद्धवालः सर्वशुद्धवालो मणिवालकाशिनः चेतः चेताक्षोरुणसे रुद्राय पशुपतये कर्णाय अवैकारो रुद्राणवो रूपाः पारजन्याः। हरि ओं मायथ पया स्नानं ओं पयः पृथिव्यां पयो कधीव पयो दिव्यान्तरिक्षे पयोदाः पयसुतिः प्रदिशः सन्तु मह्यम्। भगवते गङ्गणपतये नमः। ह्रीं गौर्यै नमः। पया स्नानान्ते जलस्नानं समर्पयामि। अथ दधि स्नानं मायों। हरि ओं मायों दधिग्रावणो अकारि संकिशोरशवाजिनः सुरभिनो मुखागर्भणायुगुंभितारिकतः। भगवते श्रीगङ्गणपतये नमः। ह्रीं गौर्यै नमः। दधि स्नानं समर्पयामि। दधि स्नानान्ते पुनः जलस्नानं मायों। हरि ओं मायथ दधिग्रावणो अकारि संकिशोरशवाजिनः सुरभिनो मुखागर्भणायुगुंभितारिकतः। ओं गङ्गणपतये नमः। ह्रीं गौर्यै नमः। दधि स्नानान्ते जलस्नानान्ते यथ घृतस्नानं मायों। हरि ओं मायों घृतं घृतपावानः विगतं पदं पदं पावानः विगतान्तरिक्षः विरसितः प्रदिशो विदिशो दिशो दिव्याः स्वाहा। गङ्गणपतये नमः। घृतस्नानान्ते जलस्नानान्ते यथ मधुस्नानं मायों मधुबाधारितायते मधुचरन्ते सिन्धवः माधीर्णः सर्वलोकदेः मधुरतरोकसो मधुरताधिपतिरजः मधुयोऽसुरः पिता मधुमानो वनस्पतिर्मधुमानस्तु सूर्यः मार्धेर्गावो भवन्तु नः। मधुस्नानान्ते जलस्नानान्ते यथ शर्करा स्नानं मायों अभागुं रसमृगयसं सूर्ये सन्दगुं समाहितं मायवागुंस्य जोरस्तम्भो गृणान्यतमं पयाम गृहीतोऽसीन्द्राय द्वादिष्टं गृह्णामि खदेशो निरिन्द्राय द्वादिष्टं भूर्भुवस्वः गङ्गणपतये नमः। मिलितपञ्चामृतस्नानं मायों मूर्छ मे शूनता च मे पैश मे घृतं च मे मधु च मे धृति च मे सफेद च मे घृति च मे वृषि च मे जयद्रं च ओं गङ्गणपतये नमः। ह्रीं गौर्यै नमः। मिलितपञ्चामृतस्नानं समर्पयामि। मिलितपञ्चामृतस्नानान्ते शुद्धोदकजलस्नानं मायों। हरि ओं मायों शुद्धवालः सर्वशुद्धवालो मणिवालकाशिनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय पशुपतये अवलिकारो रुद्राणवो रूपाः पारजन्याः। शुद्धोदकजलस्नानं मा स्वच्छीकरणं मा। ओं गङ्गणपतये नमः। स्वच्छीकरणं निर्मलीकरणं मा।